तस्मै नमः. पृष्ठे भ्राम्यता मन्दमन्दरगिरिग्रामाग्रगण्डूयनायि निद्रानोः कमठाकृतेर् भगवत श्वासादिनाः पाण्डुव यल् संस्कारकलानुवर्तनवशाद्वेलानिधेनम्बसं यातायातमदन्दिनं जलनिधेर्नाद्यादि विश्राम्यति. पुराणसङ्ख्यातं भूतिमस्य वाक्यप्रयोजने दानन्दानस्य माहात्म्यं पाठादेष्टिबोधः. ब्राह्मं दशकसहस्राणि पात्म्यं पञ्चोनषष्टि च श्रीवैष्णवं त्रयोविंशच्चतुर्विंशति शैवकं दशाष्टौ श्रीभागवतं नारदं पञ्चविंशति मार्कण्डं नववान्यं च दशमं च चतुश्शतं चतुर्दश भविष्यं स्यात् तथा पञ्चशतानि च दशाष्टौ ब्रह्मवैवर्तं लिङ्गमेकादशैकं चतुर्विंशतिवाराहमेकाशीतिसहस्रकं स्कान्दं शतं तथा चैकं वामनं दशकीर्तिनं कौर्मं सप्तदशाख्यातं मानसं दश एकोनविंशतितौ वर्णं ब्रह्माण्डं द्वादशैकतो एवं पुराणसन्दोहश्चतुर्लक्षोदाकृतः तत्राष्टादशसहस्रं श्रीभागवतमिष्यते. इदं भगवता पूर्वं ब्रह्मणेनाभिवर्णय स्थिताय भवभीताय कारुण्यः सम्प्रकाशितम्. आदिमध्यावसानेषु वैराग्याख्यानसंयुतं हरिलीलाकथाव्रातामृतानन्दितसत्सुरम् सर्ववेदान्तसारं यद्ब्रह्मात्मैकत्वलक्षणं वस्तु अद्वितीयं तन्निष्ठं कैवल्यैकप्रयोजनम्. प्रौष्ठवद्यं पौर्णमास्यं हेमसिंहसमन्वितं ददानियो भागवतं स याति परमां गतिम्. राज्यन्ते तावदन्यानि पुराणानि सताङ्गणे यावन्न दृश्यते साक्षात् श्रीमद्भागवतं परम्. सर्ववेदान्तसारं श्रीभागवतमुच्यते तद्रसामृततृप्तस्य नान्यत्र स्यात्किलदिक्कुचिरे. निम्नगानां यथा गङ्गा देवानाम् अच्छितो यथा वैष्णवानां यथा शम्भो पुराणानां तथा क्षेत्राणां चैव सर्वेषां यथा काशी ह्यन्तमा तथा पुराणं प्रधानं श्रीमद्भागवतं दियाः. श्रीमद्भागवतं पुराणमबलं यद्वैष्णवानां प्रियं यस्मिन् पारमहंस्यमेकमबलं ज्ञानं परं गीयते तत्र ज्ञानविरागभक्तिसहितं नैष्कर्म्यमाविष्कृतं तच्छृण्वन् विवदन् विचारणपरो भक्त्या मुच्यते. कस्मै येन विभासितो यमतुलो ज्ञानप्रदीपः पुरा तद्रूपेण जनार्दनाय मुनये कृष्णाय तद्रूपिणा योगीन्द्राय तदात्मनाथ भगवद्नाथाय कारुण्यद तच्छुद्धं विमलं विशोकममृतं सत्यं वदं धीमहि. नमस्तस्मै भगवते वासुदेवाय साक्षिणे यैदं कृपया कस्मै व्यासचक्षे मुमुक्षवे योगीन्द्राय नमस्तस्मै योगाय ब्रह्मरूपिणे संसार सर्पदष्टै यो विष्णुदातममुञ्जे. भवे भवे यथा भक्ति पादयोस्तव जायते तथा कुरुष्व देवेश नाथस्त्वं नो यतः प्रभो. नाम संकीर्तनं यस्य सर्वपापप्रणाशनं प्रणामो दुःखशमनः तन्नमामि हरिं वरम्. सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द. इति श्रीमद्भागवते महापुराणे वैयासिक्याम् अष्टादशसहस्रे पारमहंस्यां संहितायां द्वादशस्कन्धे त्रयोदशोऽध्यायः. इति द्वादशस्कन्धः समाप्तः. सम्पूर्णोऽयं ग्रन्थः त्वदीयं वस्तु गोविन्द तुभ्यमेव समर्पये.